राशेरर्धं भवेत् होरा, तस्य गणना सम विषम राशिक्रमेण भवति। अर्थात विषम राशौ शून्यतः 15 प्रथम होरा सूर्यस्य, द्वितीय होरा चन्द्रस्य भवति। तथैव समराशौ शून्यतः 15 अंश यावत् प्रथम होरा चन्द्रस्य एवं द्वितीय होरा सूर्यस्य भवति। एतत्तु वयं पठितवन्तः। षड्वर्गविषये अयं होरा द्वितीयवर्गः अस्ति, किन्तु अत्र अद्य प्रायोगिकरूपेण अर्थात् कुण्डली दृष्ट्वा तस्य साधनं कथं करणीयम् इति पश्यामः। अस्माकं पार्श्वे भवति कुण्डली, एतत् जन्माङ्गचक्रः इति। अत्र राशिः अपि भवन्ति, वृश्चिकलग्नस्य कुण्डली अस्ति एतत्। द्वितीय अस्माकम् अपेक्षितं वर्तते अंशात्मकमानम्। एतत् ग्रहस्फुटाः भवन्ति, तस्य अंशात्मकमानम् अपेक्षते। अत्र ग्रह अपि कुण्डल्यां भवति, अतः चिन्ता नास्ति। अग्रिम भवति सर्वादौ समविषमरूपेण एतस्य पार्टीशन् भवति। सम राशौ कः ग्रह, विषम राशौ कः ग्रह, अग्रे पश्यामः। गणितकर्तव्यं कुर्मः चेत् तदा। द्वितीय होरा राशिरर्धं भवति, तत् वयं जानीमः। कथं? राशेः मानं 30 अंशात्मकं भवति, भागद्वयं भवति। प्रथम होरा 15 अंशात्मकं होरा भवति, एकस्मिन् राशौ होरा द्वयम् आगच्छति। नियमः भवति, प्रथमनियमः अस्ति प्रथम होरा शून्यतः 15 अंशपर्यन्तं प्रथम होरा इति नियमः। द्वितीय होरा 15 तः 30 अंशात्मक यावत् द्वितीय होरा। अत्र अन्य नियमः आगच्छति, विषमराशिषु किं भवति? शून्यतः 15 अंश यावत् सिंहस्य इत्युक्ते सूर्यस्य होरा भवति। सिंहराशौ गच्छति ते ग्रहाः, ये विषमराशौ शून्यतः 15 अंशं भवति। किन्तु 15 तः 30 अंशं यावत् गच्छति चेत् ये ग्रहाः, सः कर्कस्य होरा इत्युक्ते चन्द्रस्य होरां गच्छति, कर्कराशौ गच्छति। एवमेव समराशि अत्र भवति। समराशौ ये शून्यतः 15 अंशं यावत् भवति ग्रहाः, चन्द्रस्य होरां गच्छति इत्युक्ते कर्कराशौ गच्छति। एवमेव 15 तः अग्रे 30 अंश यावत् सूर्यस्य होरां गच्छति। कथं? वयं गणितं कुर्मः तदेव ज्ञायते। सर्वादौ होराचक्रं निर्माणं कथं भवति? पाठद्वयं भवति, खण्डद्वयम् एव भवति होराचक्रे। सूर्य चन्द्र द्वयोः होरा भवति। एतत् कारणात् सर्वप्रथम अस्माकं स्फुटः लग्नस्फुटम् अपि भवति। कस्मिंश्चित् होरां तु गच्छति लग्न। कथं गच्छति पश्यामः। लग्नम् अस्ति 15 तः न्यूनम् अस्ति, किन्तु वृश्चिक अत्र पश्यामः चेत् वृश्चिक अस्ति समराशौ अस्ति लग्न। समराशौ नियमः कः? 15 तः शून्यं न्यूनम् अस्ति चेत् चन्द्रस्य होरां गच्छति, अतः लग्नं गच्छति चन्द्रस्य होराम् इत्युक्ते कर्क। अतः कर्कराशिः अस्ति, अत्र लग्नं गच्छति। एवमेव अस्माकं पार्श्वे लग्न अस्ति कर्कस्य, द्वितीय अस्ति सिंहस्य, होराद्वयम्। अत्र द्वितीय अस्ति सूर्यस्फुटः। सूर्यस्फुट अंशात्मकं भवति। अत्र सूर्य कुत्र अस्ति? कन्यायाम् अस्ति। कन्या समराशि। समराशिः नियमः कः? समराशि शून्यतः 15 चन्द्रस्य होरां गच्छति ग्रह। एवमेव अस्ति, 15 न्यूनमेव अस्ति, अतः एतत् गच्छति चन्द्रस्य होरा। द्वितीय अस्ति चन्द्रः। चन्द्र स्वयं अस्ति अत्र लग्ने अस्ति। वृश्चिक राशि समराशि। पुनः समराशिः नियमः कः? समराशिः शून्यतः 15 यावत् कर्कस्य होरां गच्छति। एतत् अस्ति चन्द्रः 8 अंशात्मकम् अस्ति।
द्वितीय अस्ति मङ्गल। मङ्गल अत्र अस्ति अस्माकं मङ्गलः कुत्र अस्ति? मङ्गल अपि वृश्चिक राशौ अस्ति, समराशौ अस्ति। समराशेः नियमः 15तः पूर्वं भवति तो गच्छति कर्क इत्युक्ते चन्द्रस्य होरां। मंगल बुध अस्माकं बुधः अस्ति कन्यायां। कन्या अपि समराशि। समराशि अस्ति चेत् एवम् अंशात्मकमानं न्यूनम् अस्ति, 15 डिग्री तः न्यूनम् अस्ति, अतः एतत् अपि गच्छति चन्द्रस्य होराम्। अन्यस्ति अस्माकं गुरु। गुरु कुम्भराशौ अस्ति। कुम्भराशः विषमराशि। विषमराशेः नियमः कः? विषमराशौ विषमराशेः नियमः अस्ति शून्यतः 15 सूर्यस्य होरा भवति। सूर्यस्य तो अस्माकं गच्छति, किन्तु एतत् गुरु गच्छति सूर्यस्य होरा, 15 यावत् सूर्यस्य होरां गच्छति। शुक्र, इदानीं शुक्रः अस्ति अस्माकं सिंहराशौ। सिंहराशौ विषमराशि, किन्तु अंशात्मक अधिकम् अस्ति, 15तः अग्रे अस्ति। अत्र नियमः कः? 15तः अग्रे भवति चेत् कर्कस्य होराम् इत्युक्ते चन्द्रस्य होरां गच्छति शुक्र। एवमेव शनि अपि अत्रैव अस्ति, सिंहराशः विषमराशि अस्ति। विषमराशेः नियमः कः? अत्र शनि अग्रे अस्ति, 30 अंशात्मक पर्यन्तं गच्छति। अत्र भवति कर्कस्य इत्युक्ते चन्द्रस्य होरां गच्छति एतत् शनि। राहु केतु। राहु अस्ति अस्माकं मीनराशौ। मीनराशि समराशि। समराशेः नियमः भवति, किन्तु 5 अंशात्मक एव अस्ति, अतः चन्द्रस्य होरां गच्छति। केतु अपि एवमेव अत्र अस्ति चन्द्रस्य होराम्। अस्माकं होरा सेपरेट् अभवत्, कस्मिन् होरां कः ग्रहः अस्ति एतत्। किन्तु वयं यदा कुण्डली निर्माणं कुर्मः सॉफ्टवेयर माध्यमेन अन्य कुत्रचित् पश्यामः च अस्माकं पार्श्वे होरा कुण्डली एतत् आगच्छति। अस्माकं एतत् कर्क एवं सिंह द्वयोः भवति, एकस्मिन् पार्श्वे सर्वे ग्रहाः भवति। अत्रापि आगन्तुं शक्यते, अत्रापि। एतत्तु साधनात् परमेव ज्ञायते। यदा एतत् पश्यामः वयं, तदेव अग्रे फल आदेशः कुर्मः। यदा कन्या जातकः अस्ति तु होरा लग्न कर्कस्य होरायां भवति चेत् शुभम्, एवमेव अग्रे भवति। अस्तु, धन्यवादः।